श्रीमद् वाल्मीकि रामायणं किष्किंधाकांडं तृतीयः सर्गः धृतभिक्षुवेषो हनुमान् रामलक्ष्मणा उपेत्य कृतप्रणामः कौयुवामिति पृष्ट्वा श्रावित सुग्रीवेति वृत्त तत्स्व स्नेह संग्रहाकांक्षा न्यवेदि हनुमत् व्यवहार चातुरी तुष्टो रामस्तद्वेद व्याकरण वेतृत्वं श्लाघते रामेणानुमतो लक्ष्मणो रामस्य सुग्रीवेण साकं स्नेहाकांक्षां व्यनक्ति वचो विज्ञाय हनुमान् सुग्रीवस्य महात्मनः पर्वता दृश्यमुकातु पुप्लवे यत्र राघवौ कपिरूपं परित्यज्य हनुमान् मारुतात्मजः भिक्षुरूपं ततो भेजे षड्बुद्धितया कपिः ततश्च हनुमान् वाचा श्लक्ष्णया सुमनोज्ञया विनीतवदुपागम्य राघवौ प्रणिपत्य च आबभाषे च तौ वीरो यथावत् प्रशशंस च सम्पूज्य विधिवत् वीरौ हनुमान् वानरोत्तमः उवाच कामतो वाक्यं मृदु सत्यपराक्रमौ राजर्षि देव प्रतिमौ तापसौ संशितव्रतौ देशं कथमिमं प्राप्तौ भवन्तौ वरवर्णितौ त्रासयन्तौ मृगगणानन्यान् श्रवणचारिणः पम्पातीररुहान् वृक्षान् वीक्षमानो समन्ततः इमां नदीं शुभजलां शोभयन्तौ तरस्विनौ धैर्यवन्तौ सुवर्णाभौ कौयुवां क्षीरवासवाससौ निःश्वसन्तौ वरभुजौ पीडयन्ता विमाः प्रजाः सिंहविप्रेक्षितौ वीरौ महाबलपराक्रमौ चक्रचापनिभे चापे गृहीत्वा शत्रुनाशनौ श्रीमन्तौ रूपसम्पन्नौ वृषभश्रेष्ठविक्रमौ हस्तिहस्तोपप्रभुजौ द्युतिमन्तौ नरषभौ प्रभया पर्वतेन्द्रोऽसौ युवयोरवभासितः राज्याहार्व मरप्रख्यौ कथं देशमिहागतौ पद्मपद्रेक्षणौ वीरौ जटामण्डलधारिणौ अन्योन्यसदृशौ वीरौ देवलोकदिहागतौ यदृच्छवेव सम्प्राप्तौ चन्द्रसूर्यौ वसुन्धरां विशालवक्षसौ वीरौ मानुषौ देवरूपिणौ सिंहस्कन्धौ महोत्साहौ समदाविवसा गोवृषौ आयताश्च सुवृत्ताश्च बाघवः परिगोपमाः सर्वभूषणभूषार्हा किमर्थं न विभूषिताः उभौ योग्यावहं मन्ये रक्षितुं पृथिवीमिमां ससागरवनां कृत्स्नां विन्ध्यमेरु विभूषिताम् इमे च धनुषि चित्रे श्लक्ष्णे चित्रानुलेपनौ प्रकाशे ते यदेन्द्रस्य वज्रे हेमविभूषिते सम्पूर्णाश्च शितैर्बाणैस्तूनाश्च शुभदर्शनाः जीवितान्तकरैर्गोरै अज्ज्वलद्भिरिव पन्नगैः महाप्रमाणौ विपुलौ तप्तहाटकभूषणौ खड्गवेतौ विराजिते निर्मुक्तभुजगाविव एवं मां परिभाषन्तं कस्माद्वै नाभिभाषतः सुग्रीवो नाम धर्मात्मा कश्चिद्वानरपुङ्गवः वीरो विनिकृतो भ्रात्रा जगद्भ्रमति दुःखितः प्राप्तोऽहं प्रेषितस्तेन सुग्रीवेण महात्मना राज्ञा वानरमुख्यानां हनुमान् नाम वानरः युवाभ्यां स हि धर्मात्मा सुग्रीवः सव्य
मिच्छति तस्य मां सचिवं वित्तं वानरं पवनात्मजं भिक्षुरूप प्रतिसन्नं सुग्रीव प्रियकारणात् ऋष्यमुखादिह प्राप्तं कामगं कामचारिणम् एवमुक्त्वा तु हनुमांस्तौ वीरौ रामलक्ष्मणौ वाक्यज्ञो वाक्य कुशलः पुनर्नोवाच किञ्चन एतच्छ्रुत्वा वचस्तस्य रामो लक्ष्मणमब्रवीत् प्रहृष्टवदन श्रीमान् भ्रातरं पार्श्वतस्थितं सचिवोऽयं कपीन्द्रस्य सुग्रीवस्य महात्मनः तमेव काङ्क्षमानस्य ममान्तिकमिहागतः तमभ्यभाष सौमित्रे सुग्रीवसचिवं कपिं वाक्यज्ञं मधुरैर्वाक्यै स्नेहयुक्तमरिन्दमम् नानृद्वेदविनीतस्य नायर्जुनवेदधारिणः नासामवेद विदुषः शक्यमेवं विभाषितुम् नूनं व्याकरणं कृत्स्नं मे अनेन बहुधा श्रुतं बहुव्याहरतानेन किञ्चित् अपशब्दितं न मुखे नेत्रयोश्चापि ललाटे च भ्रुवोस्तथा अन्येष्वपि च सर्वेषु दोषः संविदितः क्वचित् अविस्तरमसिन् सन्दिग्धम् अविलम्बितमव्यथम् उरस्थं कण्टगं वाक्यं वर्तते मध्यमस्वरं संस्कारक्रमसम्पन्नाम् अद्भुतमविल अविलम्बिताम् उच्चारयति कल्याणी वाचं हृदयहर्षिणीम् अनया चित्रया वाचा त्रिस्थानव्यञ्जनस्थया कस्य नाराध्यते चित्तं मुद्यतात् सेररेरपि एवं विधो यस्य धूतो न भवेत् पार्थिवस्य तु सिध्यन्ति हि कथं तस्य कार्याणां गतयो नघ एवं गुणगणैर्युक्ता यस्य स्युः कार्यसाधकाः तस्य सिध्यन्ति सर्वेऽर्थ दूतवाक्यप्रचोदिताः एवमुक्तस्तु सौमित्रिः सुग्रीवसचिवं कपिम् अभ्यभाषत वाक्यज्ञो वाक्यज्ञं पवनात्मजं विदितानौ गुणा विद्वन् सुग्रीवस्य महात्मनः तमेव चावा मार्गावः सुग्रीवं प्लवगेश्वरं यथा ब्रवीषि हनुमन् सुग्रीववचनादिह तत्तथा हि करिष्यावो वचनात्तव सत्तमम् तत्तस्य वाक्यं निपुणं निशम्य प्रहृष्टरूपः पवनात्मजः कपिः मनस्समादाय जयोपपत्तो सख्यं तदा कर्तुमियेष ताभ्याम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे तृतीयः सर्गः।